नमस्ते प्रिय प्रेक्षक। अत श्रीमदा वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः ध्यानयोगमिति षष्ठतमाध्यायात् समुद्धृतः सप्तविंशतितमः श्लोकः अहमत्र पठामि। प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषम्। श्लोकस्य पदच्छेदः प्रशान्तमनसं हि येनं योगिनं सुखम् उत्तमम् उपैति शान्तरजसं ब्रह्मभूतम् अकल्मषम्। अनन्तरमन्वयः शान्तरजसं प्रशान्तमनसम् अकल्मषं ब्रह्मभूतं येनं योगिनम् उत्तमं सुखम् उपैति हि। अन्ते सारांशश्च रजोगुणान् उपेक्ष्य सर्वकामान् परित्यज्य शान्तचित्तं पापरहितं ब्रह्मत्वं प्राप्तं च येनं योगिनम् उत्तमं सुखं स्वयमेव प्राप्नोति इति श्लोकस्य सारांशः। धन्यवादः।